शन्नो मित्रसंवरणः शन्नो भवत्पर्यमां शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वमेव प्रत्यक्षं ब्रह्म वदिष्यामि ऋतं वदिष्यामि सत्यं वदिष्यामि तन्मामवदो तद्भक्तारमवदो अवदु माम् अवदु भक्तारम् ओम शांति शांति शांतिः शन्नो मित्रसंवरणः शन्नो भवत्पर्यमां शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वामेव प्रत्यक्षं ब्रह्मावादिदं ऋतमवादिदं सत्यमवादिदं तन्मामावीत् तद्भक्तारमावीत् आवीग्माम् आवीत् भक्तारम् ओम शांति शांति शांतिः सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहैः ओम शांति शांति शांतिः नमो वाचे यातो दितायादानुचिता तस्यै वाचे नमो नमो वाचे नमो वाचस्पतये नमः ऋषिभ्यो मन्त्रगतिभ्यो मन्त्रपतिभ्यो मामागणयो मन्त्रगतो मन्त्रपते पराधां वैश्वदेवी वाचमुत्यादकं शिवां जुष्टां जुष्टां देवेभ्यः सर्वमेद्यो सर्व पृथिवी सर्व विश्वमयं जगते सर्वतन्त्र सदोर्य सदम्म ब्रह्म प्रजापति भूतं वदिष्ये भुवनं वदिष्ये तेजो वदिष्ये यशो वदिष्ये तपो वदिष्ये ब्रह्म वदिष्ये सत्यं वदिष्ये तस्मा अहमिगमुपस्तरणं प्रजायै पशूनां भोजादमुपस्तरणमहं प्रजायै पशूनां भोजादं प्राणापानौ मृत्योर्माभागं प्राणापानौ मामाहादिष्टं मधुमदिष्ये मधुजनिष्ये मधुभक्षामि मधुमदिष्यामि मधुमदीर्देवेभ्यो वाचमुत्यादकं सश्रूषेण्याः मनुष्येभ्यस्तन्मा देवा अवन्तु शोभायै पितरो न वदन्तु ओम शांति शांति शांतिः तच्छयो रावणीमहे गातुं यज्ञाय गातुं यज्ञपतये देवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं चिरादिभेषजं सन्नो अस्तु द्युपते सञ्जजुष्पते ओम शांति शांति शांतिः यजमानस्य सककुटुम्बानां ग्रामवासीनां नगरवासीनां सककुटुम्बानां सर्वारीष्टशान्तिरस्तु तदास्तु।